गुडीपाडवा उत्सवः हिन्दूनां नववर्षस्य आरम्भः इति मन्यते। गुडीपाडवा उत्सवस्य इतिहासः अपि बहु रुचिकः अस्ति। पुराणेषु लिखितमस्ति यत् अस्मिन् दिने ब्रह्मदेवः सृष्टेः आरम्भं कृतवान्। अन्ये जनाः वदन्ति यत् शालिवाहन नामकः एकः शूरः वीरः राजा आसीत्। सः शत्रून् पराजयित्वा विजयं प्राप्तवान्। तस्य विजयस्य स्मरणार्थं जनाः गुडिं स्थापयन्ति। तदर्थं गुडि विजयस्यापि एकः प्रतीकः अस्ति। अस्मिन् शुभदिने जनाः प्रातःकाले शीघ्रम् उत्थित्वा स्नानं कृत्वा मन्दिरं गच्छन्ति, देवान् नमन्ति। गृहमागत्य गृहात् बहिः गुडिं स्थापयन्ति। गुडि इत्युक्ते किं? गुडि इत्युक्ते एकः बृहत् स्तम्भः भवति। तस्य उपरि एकं नूतनं वस्त्रं बद्धं भवति। तत्र उपरि ताम्रम् अथवा रजनम् एकं कलशं स्थाप्यते। तस्मात् निम्बपत्राणि, आम्रपत्राणि, शर्करखण्डाः, पुष्पमालाः च बद्धं भवन्ति। जनाः मित्रैः सह, बान्धवैः सह उत्सवः आनन्देन आचरन्ति। गुडि सौभाग्यस्य, विजयस्य, समृद्धेः च प्रतीकः अस्ति। वदन्ति गुडि सौभाग्यं शुभं च गृहं प्रति आनयति। तदर्थं वयं सर्वे गुडीपाडवा उत्सवः आनन्देन सौभाग्येन च आचरामः। धन्यवादः।